अत्र प्रभाज्ञानकलास्तासां महत्त्वं बुद्ध्यात्युपगृहीति तत्त्वादिभिप्रेतं स्वं समर्थग्रहं प्रतीति शब्दस्पर्शादयः श्रोत्रादीनीन्द्रियाण्याम् अर्थाः। आश्रय द्विप्रकारः भवति, स्थितिकारणमाश्रयः केवलाश्रयः। जी दोनों जी प्रथमेन न द्वितीयेन दृष्टान्तेन प्रदीपस्य यथा आज्यतैरादिदृष्टान्तः भवति तथैव स्थितिकारणमाश्रयः भवति ओजस् धातुः, क्षेत्रज्ञस्य ओजस् धातुः स्थितिकारणम् अपि भवति और द्वितीयं स्थितिस्फुरणकारणतया केवलाश्रयभूतं भवति। यथा मेघस्फुरणकारणं, मेघस्फुरणायाः विद्युत् इति तडित् इत्यस्य मेघस्फुरणं भवति कारणम्, एवमेव क्षेत्रज्ञस्य तत्र भवति ओजस् धातुः आश्रय। तर्हि एव केवलं ये ऊर्ध्वरेतसाम् एव क्षेत्रज्ञेन तादात्म्यं भवति। ये नाना क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारतः एकः क्षेत्रः नानाविधेषु क्षेत्रेषु यद् वर्तते तेन तादात्म्यं तेन वा ऐक्यं केवलं मूर्धरेतस आश्रमिणाम् एव सम्भाव्यते, गृहस्थादीनां न भवति। अत्र प्रभाज्ञानकलास्तासां महत्त्वं बुद्ध्यादि उपब्रह्मितत्वात् अभिप्रेतम्। स्वं समर्थग्रहं प्रतीतिः शब्दस्य शब्दस्पर्शादयः श्रोत्रादीनीन्द्रियाणाम् अर्थाः। बहुद्वारेण कुम्भेन संवृतस्य हविर्भुजः यथा तेज प्रसरति समीपालोकशक्तिमत् तथा देहवृतस्यापि क्षेत्रज्ञस्य महात्विषः। इसमें दक्षिणामूर्तिस्तोत्रे एकः श्लोकः वर्तते। दक्षिणामूर्तिस्तोत्रं कश्चित् जानाति अत्र उपस्थितेषु कक्षायां? नानाछिद्रघटोदरस्थितमः दीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते। अस्य उत्तरार्धं ज्ञायते केनचित्? नानाछिद्रघटोदरस्थितमः दीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते। ये उत्तरार्धः न स्मृति। ज्ञानं बहिस्पन्दते। यत् साक्षात्करणात् भवेन पुनरावृत्तिर्भवाम् हाँ, यत् साक्षात्, ये तो अग्रे वर्तते, उपरि वर्तते। जानामि इति तमेव भान्तम् हाँ, जानामि इति तमेव भान्तम् अनुभाति एतत् समस्तं जगत् तस्मै तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। एतस्मात् भवता किं पठ्यते प्रत्यहं? नहीं, प्रतिदिनं पाठं करिष्यति परन्तु स्मृतं न। स्मृतं। इदानीं पुस्तकात् अधिगतम्। जी स्वामी क्या नानाछिद्रघटोदरस्थितमः दीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामि इति तमेव भान्तमनुभाति एतत् समस्तं जगत्। ये जगत् केवलं तमेव भान्तं, तस्य यत्र अनुकृत्यधिकरणे यत् अधीयते तमेव भान्तम् अनुभाति। तद्वत् तस्य स्वप्रकाशात्मनः क्षेत्रज्ञे सती एव अंतःकरणादि अवच्छिन्ना वृत्तिः नेत्रादिद्वारेण कर्मेन्द्रिय ज्ञानेन्द्रियादिद्वारेण बहिर्निर्गत्य व्याप्यान् घटादीन् व्याप्नोति। जानामि इति तमेव भान्तम् अनुभाति एतत् समस्तं जगत्। तमेव भान्तम् अनुभाति। ये स्वप्रकाशात्मनः स्वप्रकाशस्य भासमाने सती एव इन्द्रियादीनां तत्तद् विषय ग्रहण योग्यता भवति। तत् कथं भवति? बहुद्वारेण कुम्भेन संवृतस्य हविर्भुजः मन्ये यथा तेजः समीपालोकशक्तिमत् तेजः प्रसरति तथा देहवृतस्यापि क्षेत्रज्ञस्य महात्विषः। क्षेत्रज्ञस्य ये महान
भ्राजमानस्य स्वप्रकाशस्य स्वप्रकाशात्मनः क्षेत्रज्ञस्य नाना करणेन्द्रिय ज्ञानेन्द्रिय कर्मेन्द्रिय अंतःकरण इत्यादि द्वारेण तस्य तेजः बहिर्निर्गच्छति। अच्छा जी। नभः श्रोत्र इति श्रोत्रेन्द्रिये स्वांशेन स्थित अचये अस्मिन् द्वाविंश तमः श्लोकः न व्याख्यातः। इंद्रियाणां स्वस्वार्थेषु प्रवर्तन नियमः। इंद्रियैः संप्रवर्तन्ते स्वं समर्थं गृहं प्रति। नभश्रोत्रे निलश्चरमणि अग्न्यश्चाक्षुश्च धोदकं जिह्वायाम् अवनिग्रहणः इत्थमर्थप्रवर्तनम्। इंद्रियाणाम् अर्थविशेषनियमहेतुमाह नवः इति इत्थम् इति एतद् सम्बन्धानुसारेण इत्यर्थः। पठ्यताम्। नभश्रोत्र इति श्रोत्रेन्द्रिये स्वांशेन स्थित आकाशः। यदुक्तं तैजस वैकारी वैकारिक अहंकारयोर्भूतान् अनुगतयो इति यदा यद्वा विषय सप्तमीयं श्रोत्रेन्द्रिय विषय विशेषतया आकाशस्थिति इति अर्थप्रवर्तनं स्वे स्वे अर्थे श्रोत्रादीनां प्रवृत्ति। स्वं समर्थकं प्रति तत्र अन्येन तत्र श्रोत्रादिभ्यः गन्धः न ज्ञायते, श्रवणेन रसं न ज्ञायते। सर्वेषाम् इन्द्रियाणां स्वस्वविषयाणाम् एव ग्राहकत्वं भवति इति नियमः वर्तते। श्रोत्रेन्द्रिय विषयतया आकाशस्थित अर्थप्रवर्तनं स्वे स्वे अर्थे श्रोत्रादीनां च प्रवृत्तिः। कार्यतः संप्रधार्यत इत्युक्तम् इति। दोषो वा सादृश्यो वा क्रियातः संप्रधार्यते इत्यत्रेति भावः तदा यदा पित्तं मरुन्नुन्नं विलीनं प्रविलापयेत धातुस्तदा क्रमादरक्तं लसीकां द्रावयेत क्षणात्। कार्यतः संप्रदाय ये कार्यतः संप्रदार्यत इति युक्तम्। इदाग्रे पठ्यते। कार्यतः संप्रदार्यत अस्य को अर्थः सवादोषो वा सदोषो वा क्रियातः संप्रधार्यते इत्यत्र भावः। दायेति। तत्र यद् दोषे कार्यतः दोषाणां यदा पित्तं मरुन्नुन्नं विलीनं प्रविलापयेत् धातोस्तथा क्रमादरक्तं लसिकां द्रावयेत् क्षणात्। यदा मरुन्नुन्नं पित्तं विलीनं तदा धातून् प्रविलापयेत् क्षणात् रक्तं लसिकां द्रावयति। लसिका रक्तत्वचोरन्तरालस्थाम्। अस्य आङ्ग्लभाषायाम् अस्य लिम्फ इति नामधेयः भवति। लसिका तत्र त्वक् और अस्य अन्तर्वर्ती कश्चित् द्रवः भवति। एवमेव कफ इत्यादि कफवात इत्यादिभ्यः मरुतः प्रेरणया लसिकां द्रावयति। विलीनं द्रवीभावं प्राप्तं धातून् प्रविलाप विलापनम् इत्यर्थः प्रगालनं न भवति, किन्तु प्रगालने तु धातूनां क्षय एव तावत् स्यात्। अत एव प्रविलापनम् इत्यस्य अर्थः व्यापनं द्रावणं वा कृतम्। कदाचित् पित्तं वायुना नोदितं विलीनं द्रवीभावं प्राप्तं स्यात्। पित्तं प्रायशः कठिनं भवति। तदाच तत्तथाविधं पित्तं धातून् प्रविलापयेत्। प्रविलापं व्यापनं यद्वा द्रवणं तदा च रक्तधातुर्लसिकां क्षणात् दुद्रावयति। लसिकां रक्तत्वचोरन्तरालस्थितो अर्थविशेषः। सादृता रोमरन्ध्रैर्बहिर्सर्वत्र कणशः प्रवर्तते तदा देहे स्वेदो लक्ष्यते। स्वेदः प्रतीयत इत्यनेन एतावदेव विद्या विधवा अगे वठ्यताम्। पित्तस्य द्रावणेन किं भवति, कफस्य किं भवति, वायोः किं भवति तत्र अग्रे वक्ष्यते।
यदा इत्यस्य अयमर्थः कदाचित् श्लेष्मा वायुना पित्तेन च प्रेरितः सन् विलीनो द्रवीभावं प्राप्तः सन्नूर्ध्वं प्रवर्तते तदा स बाष्पमश्रु नेत्रजलं प्रसेकं लालामास्य जलं च प्रवर्तयेत् इति। यदा कफ इत्यस्य अयमर्थः कदाचिश्लेष्मा वायुना पित्तेन च प्रेरितः सन् विलीनो द्रवीभावं प्राप्त सन्नूर्ध्वं प्रवर्तते तदा स बाष्पमश्रु नेत्रजलं प्रसेकं लालामास्य जलं च प्रवर्तयेत् इति। कफात्मिकास्पै इत्यस्य अयमर्थः श्लेष्मदोषविकृतिः कर्णशुष्कलीपूर्वकान् गण्डमालादिकान् वापि व्याधीन् कुर्यादिति। कर्णशुष्कुलिः कर्णपिटकः पूर्वशब्देन गण्डमाला गलगण्डः आदि शब्देन कर्म जानाति पूर्वार्जित कर्म फलभूता नित्यर्थः। गृहिणी नामेति या गृहिणी नामोक्ता सा ये गलगण्डरोगः एक घेघा भवति, घेघा रोग। ये गले तस्य ये भवति गले कश्चित् शोथः जायते। तत्र देशभाषायां घेघा इति नामधेयः भवति। तस्यैव नाम गलगण्डरोगः। गण्डमाला गलगण्डः तत् कथं भवति? कफात्मिका कर्णशष्कुले कर्णपिटके यदानीं श्लेष्मदोषे विकृतिः आगच्छति। श्लेष्मः कफ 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 धातोः कफदोषे विकृतिः यदानीम् आयाति तदानीं कर्णशष्कुलीपूर्वकं गण्डमालादिरोगाः जायन्ते। और ग्रहणी नाम कथं भवति? गृहिणी नामेति या गृहिणी नामोक्ता सा प्रसिताञ्जलि सन्निभा पात्री भवति तस्य स्थानं तत्र किक्तं पृथ अस्रिग भिन्न मित्य च अग्रणी नाम कश्चित् अंगम भवति। यथा उदरे भवति उदरः, पित्तं, कफः, ये शरीरे अवयवः भवति। तत्र प्रसृताङ्गुलिसन्निभा एका गृहिणी भवति। सा प्रसृताञ्जलिनिभा पात्री भवति उदरे। तस्याः स्थानं तु तत्र किट्टम् असृगभिन्नम् इति अत्र अवगम्यं भविष्यति। तस्मिन् शकृत् यद्वा किट्टं तत्र संगृह्यते। यदा समानः कायाग्निम् इत्युक्तयोरग्निसमानयोः स्थानमधः तस्या इत्युच्यते। प्रधानाग्निरित्यर्थः। यस्य कला धातुषु त्रिदोषेषु चोक्ता स प्रधानभूतो अग्निः। को नाम सौ इति प्रधानाग्निर्जाठरः। तो एतावता स्थूलशरीरस्य निरूपणं विधाय इदानीं सूक्ष्मशरीरं विविच्यते। तस्याधस्तात् त्रिकोणाभं ज्योतिराधारमुत्तमं विद्यते स्थानमेतद्धि मूलाधारं विदुर्बुधाः। विवरणकारेण तद कारणम् आह तस्याधस्तात् तस्य ग्रहण्या। ग्रहणी नाम तत्र आन्तरविशेषः वा भवति तस्य अधस्तात्। एक तत्र अधस्तात् भवति मूलाधारः। आधारस्थानं मूलाधारः। ततः सर्वाङ्गवान् विभुः इत्यत्रोक्तस्य क्षेत्रज्ञस्य स्थानं तस्य अधस्तात् इत्युच्यते। पठ्यताम्। तत्र संगत्यन्तरम् आह तत्कारणं माहेति जाठराग्ने कारणं चिदग्नि यद्वा तेजसो ज्ञानक्रियाशक्तिमयोऽग्नि प्राणलक्षणस्तस्य विकृतिमात्रं जाठरोऽग्नि प्राणश्च तेजसकारणं च भाग्यः स एव चिदग्निरिति त्रिकोणावमिति तप्त हाटक प्रख्यातोपलक्षणं ज्योतिराधारम् इति क्षेत्रज्ञस्वरूपलक्षणस्य ज्योतिषा स्थानम् इत्यर्थः। सन्तन्यान्यपि स्थानानि तेष्वेतत्प्रकृष्टमित्युत इमत्युक्तं मूलाधारं विदुरिति। यदा चक्षते गुदात्तु द्वयंगुलादूर्ध्वं मेढ्रातु द्वय अंगुलात् अधः इत्यादि।
तत्र स्वादमल लवण तिक्त। अच्छा, ये प्रभावाद माधुरी भवति षड्रस निष्पत्ति। षड्रसः मधुराम्ल लवण तिक्त कटु कषाय रसाः षड्विधा भवन्ति न वा? येषां रसानां कस्मिन् कस्मिन् जी स्वामी। चक्रे स्थितिर्भवति इति अग्रे निरूपयिष्यते। तत्र स्वादमल तत् स्वादु अमल लवण तिक्तोष्ण कषायकाः षड्रसा कथिता भूतो विकृत्या द्रव्य माश्रिताः। 31 में तत्प्रभाव अथाहरितं षड्रसम् मातुर्भुक्तरसात्मवत् यथा समानः कायाग्निं सन्धुक्षयति तदा गृहण्यां शकृति इत्याद्या कृतं सर्वम् अवबोधयितुम् अथाहृतम् इति आरम्भः। दोषत्रयं क्रमेण युक्त्या साधयति अथाहरितम्। आहरितं रसम् आहारः भवति। आहार सह भुवं यद् रसम् आदीयते तद्भवति आहरितम्। आहारः इत्यस्मिन् ह्रेयधातुः वर्तते। किं ये शिवमणि इति व्याकरणं न जानाति। दिनेश शर्मा जी, आहरितम् आहारः अस्मिन् आह्रियते ह्रेयधातुः वर्तते। न सन्ति किम्? आहारः। शिवमणि जी, त्रिपाठी जी। जी स्वामीचन प्रणम्यन्ते स्वामीचन। हाँ जी। आहार इत्यस्मिन् धातुः का वर्तते? आहारः वर्तते। ह्रेय धातुः वर्तते यद्वा अन्या काचित् धातुः। पश्यामि स्वामीचन। आहारो अभ्यवहारः अत्र लिखितम्। मूले तु अथाहरितं षड्रसं वापि आहारं कंठमार्गकम्। तो आहारम अभ्याहरितम स्थारितः हस्तादि संयोगेन मुखे न्यस्तम आहरितम। आहारो अभ्यवहारः षड्रसम् अपि मधुरी भवेदित्यन्वयः। क्लेक्ष्मणानुगतम् इति स्वाशयगतेन इति शेषः। नाभेरधस्ताद् आपादतलं वाताशयः हृदयादधस्तात् आदानादिभिः पित्ताशयः हृदयादूर्ध्वं मूर्धान्तं श्लेष्माशय इति विभागः। नाभैरधस्तात् पादपर्यन्तं वाताशयः हृदयादधस्तात् नाभिपर्यन्तं पित्तम् और हृदयादूर्ध्वं मूर्धान्तं श्लेष्मः। तस्य प्रभावादिति प्रवण प्रेरितस्य तस्य श्लेष्मण इति अर्थः। अच्छा, बहुतु नाम द्विवारं मात अथाहरितं षड्रसं वाप्याहारं कंठमार्गकम्। आहारम् इति तु आख्यातम्, आहरितम् आहारम् इति एवम् अस्य योजना भविष्यति। षड्रसम् आहारं कंठमार्गकं श्लेष्मानुगतं तस्य प्रभावात् मधुरी भवति। अत्र रसनिष्पत्तिः साहित्ये रसनिष्पत्तिः भिन्नप्रकारा भवति। अवाधिक्ये माधुर्यं वायुआधिक्ये अम्लः भू वायुआधिक्ये लवणः वायुआग्न्याधिक्ये तिक्तः अग्न्याधिक्ये उष्णः वायुसुखाधिक्ये वायुः आकाशाधिक्ये कषायः क्षमाम्भोग्नि क्षमाम्बुतेजः खवायुवाग्न्यनिलगो निलैः इत्युक्तक्रमेण वा रसनिष्पत्तिः। तत्र स्वादोमल लवण तिक्त उष्ण कषायकाः षड्रसा कथिता भूत विकृत्या द्रव्यमाश्रिताः।
रसानां भूत विकृतित्व प्रतिपादिनम। हाँ जी, निर्गत शिवम मुनि जी। अस्मि स्वामिजन। तो पंचमहाभूतानां अन्योन्य न्यूनातिरेक तारतम्येन मधुर अम्ल लवण तिक्त कटु कषाय रसानां निष्पत्तिर्भवति। क्षमाम्भोगनि क्षमाम्बुज अम्बुतेजः खवायुव अग्नि क्षमा खवायु अग्नि क्षमाव अग्नि अग्नि अनिलगो निलैः इत्युक्त क्रमेण रस निष्पत्तिर्भवति। वायुआधिक्ये कषायः, अग्न्याधिक्ये उष्णः। ये उष्णः कश्चित् रसः भवति किम्? तिक्त कटु कषाय तिक्त तिक्तं वा तिक्तं वैव उष्णः। हरि हरि धातु अस्ति स्वामिजन। हिरि हिरि आङ् हिरिहरणे तो आङ् ह्री भय प्रत्ययेन निष्पद्यते आहारः। तत्र स्वादु अमललवण तिक्तो उष्णकषायकाः षड्रसा कथिता भूतविकृत्या द्रव्यमाश्रिताः। भूतविकृत्या वायुवादीनां अतिरेके अतिरेके सति षड्रसाणां निष्पत्तिर्भवति। किञ्चित् ये शिवार्कमणिदीपिका निष्काश्यते। अत्र नियुज्यतां PDF फैल् नियुज्यताम्। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सकतं पंचकृत्य विदायिने चिदानंद घनस्वात्म परमार्थावभासिने। विकार शब्दान्नेति चेतना प्राचुर्यात् अस्य मीमांसा भवति। विकार शब्दादिति चेत न तत्र विकारः मयट प्रत्ययस्य अन्नमयोऽभ्यासात् तस्मिन् सूत्रे मयट प्रत्ययः कस्मिन् अर्थे वर्तते इत्यस्य विवेकः चलति। वस्तु
विकारशब्दादिति चेत् न अत्र अन्नमयादीनां ये किञ्चित् पृष्ठे अस्य पूर्वमपि किमपि अध्येयं तत्र मयड् विकारार्थः इति न तु विज्ञानमये तत्र द्वियच्च अस्य उपरि उपरि सूत्रसम्बन्धः पूर्वतरेण सूत्रसम्बन्धः किं वर्तते तत् ज्ञातव्यम् विकार शब्दान् अस्य उपरि किञ्चित् उपरि इतः न न यत्र ये स्थूलाक्षरे यत् लिखितं विकारशब्दान्नीति चेत् अस्य उपरि किञ्चित् सूत्रसन्दर्भः अत्र परमेश्वर तस्मादानन्दमयः परमेश्वर एव ननु आनंद एव ब्रह्म उच्यते तद्विकारानन्दमयः यदि परमेश्वर आनंद एव परमेश्वरः यदि यद्येष एष आकाश आनन्दः न स्यात् इत्यादिभिः एक स एको ब्रह्मण तत्र आनंद एव यदि ब्रह्म तो तद्विकारः आनन्दमयः किमर्थम् उच्यते अन्नमयः प्राणमयः और विज्ञानमयः आनन्दमयः आनन्दमयः किमर्थम् उक्तम् आनन्देव कथं न उच्यते मयटो विकारार्थत्वात् अतः आनन्दमय इति शब्दे मयट् प्रत्ययः विकारार्थे भवति आनन्दमयस्य ईश्वरत्वाभ्युपगमे ब्रह्मणो अन्य ईश्वर इति प्राप्नोति मयट् तो मयट् इत्यस्य इत्यनेन यदि विकारे मयट् भवति तो विकाटे विकार इत्यनेन ब्रह्म ईश्वरात् मयट् प्रत्ययेन तर्हि एव भवति गोमय इति उक्ते सति गो तु न भवति भवति वा गोमय नाम गोबर भवति जी स्वामीजी तो गो यस्मिन् गोमये मयट् शब्दः विकारः गवां विकारः गोमयः तो गोमयः वर्तते गौ तु न भवति गवां पृथक् भवति गोमयः एवं यदि आनन्दमयः आनन्द एव ब्रह्म तो तस्मिन् मयट् प्रत्यये कृते सति तत् ब्रह्म अन्य और ईश्वर अन्य इत्येव प्राप्यते तथा सति तस्य विकाररूपत्वाद् अनित्यत्वं च यदि विकारः तर्हि अनित्यं विकारः अपि उत्पाद्य विकारयोर्बहुभेदः नास्ति कारणे अतत्त्वतो कारणे तत्त्वतो अर्थः परिणामे सति एव विकारित्वं भवति यदि विकारित्वं तर्हि अनित्यत्वम् अंजसैव भवति च इत्याशङ्कायां विकाररूपत्वादनित्यत्वम् इति आशङ्कायामाह विकारशब्दात् न इति चेत् न कथं प्राचुर्यात् तत्र कस्मिन् अर्थे वर्तते प्राचुर्ये अर्थे ब्रह्मत्व प्रसाधनी इत्यतः आह निर्दिशयत्वेन अस्य स्थूलाक्षरे एकवारं भाष्यं मध्येषामः तदनन्तरं शिवार्कमणिदीपिका सम्यक्तया उपस्थास्यते जी उपरि क्रियते यतः आनन्दमयो अतोऽयम् आनन्द न व्यर्थः स्यात् ये व्यर्थः स्यात् से पूर्वार्थः किं वर्तते पूर्वं शुद्धिप्रार्थना व्यर्थः स्यात् अत्र अन्नादि समृद्धिफलम् उक्तं कथमस्य संसारसागरदुःखमग्नस्य जीवस्य आनन्दमयत्वाविधानम् इति चेत् न आनन्द अत्र आनन्दशब्देन परं ब्रह्म उच्यते आनन्दो ब्रह्म तैत्तिरीय उपनिषद इति श्रवणात् मयट् शब्दस्य विकारकत्वात् तत्कार्यभूतो जीव एव आनन्दमय इत्युच्यते आनंद शब्देन परम ब्रह्म और तस्य विकारभूतः कार्यभूतः जीव एव आनन्दमयः नित्यसम्पन्न शिवत्वस्य ब्रह्मणः आनन्दमयत्वाङ्गीकारे अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमया मे शुद्ध्यन्ताम् तत्र शुद्धिप्रार्थनायाः किं प्रयोजनम् यदि ब्रह्म एव आनन्दमयः ब्रह्मणि एव यदि आनन्दमयत्वं कल्प्यते विकारित्वं कल्प्यते तेन एकस्तु अनित्यत्वप्रसङ्गः
विकारित्वम् अपि आयाति, अनित्यत्वं प्रसज्यते। और द्वितीय ये यो शुद्धि श्रुति यस्य विरजा विरजा ओम इत्यस्मिन् विनियुज्यते, अन्नमय प्राणमय मनोविज्ञानमय आनंदमया मे शुद्ध्यन्ताम्। तो आनंदमयस्य यदि शुद्ध ब्रह्मणत्वं ब्रह्मस्य नित्यशुद्धरूपत्वात् तत्र शुद्धि प्रार्थना अपि व्यर्थम स्यात्। आनंदम ब्रह्मेति व्यजानाद् इत्यादिना अन्नप्राणमनोविज्ञानेषु ब्रह्मबुद्ध्यवतारक्रमेण आनंदे ब्रह्मबुद्धि प्रतिष्ठापिता, न च तत्रापि आनंदो जीव इति वक्तुं शक्यम्। अधीः भगवो ब्रह्मेति तद्विजिज्ञासस्व तद्ब्रह्मेति आनंदो ब्रह्मेति व्यजानात् इत्यादि आदि मध्यांत परामर्शेन। आदि परामर्शः किम्? अन्नं ब्रह्मेति व्यजानात्। अंत परामर्शः किम्? आनंदो ब्रह्मेति। अग्रे पठ्यताम्। जी। अंत परामर्शः आद्यंत परामर्शेन अन्नादि ब्रह्म बुद्ध्यवतारेण तस्य ब्रह्मत्वावधारणात्। हे आनंदो ब्रह्मेति व्यजानात् न सर्वादो भवति किम्? अन्नं ब्रह्मेति व्यजानात्। अन्नं ब्रह्मेति तो बीजम्। आदि परामर्शः अन्नं ब्रह्मेति व्यजानात्, अंत परामर्शः आनंदम ब्रह्मेति व्यजानात्, आनंदो ब्रह्मेति व्यजानात्। तो तत्र ब्रह्मबुद्धि अवतारेण ब्रह्मत्वावधारणं स्यादेतत्। तन्न भृगुवल्याम् अन्नादिषु मैडप्रत्ययाभावाद् आधिदैविक समष्टि शरीर प्राणमनोविज्ञानेषु ब्रह्मशरीरत्वेन प्रसिद्धेषु ब्रह्मबुद्ध्यवतारेण अवतारणक्रमेण आनंदे ब्रह्मबुद्धि प्रतिष्ठापिता इति युक्तम्। आनंदस्य ब्रह्मत्वम्। आनंदस्य ब्रह्मत्वं को उक्तम्? भृगुवल्याम्। सर्वादौ भृगुवल्ली वर्तते तैत्तिरीय उपनिषदि। एवत्र उपनिषदां तात्पर्यनिष्ठया अपि महत्वैदुष्यापेक्षा। जी। भृगुवल्यां यत् आनंदं ब्रह्मेति व्यजानात्, आनंदो ब्रह्मेति व्यजानात् इति लिखितं, तत्र ब्रह्मबुद्ध्यव अन्नमयादिषु ब्रह्मबुद्ध्यवतारणेन तस्य ब्रह्मत्वावधारणं वर्तते। किन्तु भृगुवल्यां यत् अन्नमयादिषु मयडप्रत्ययाभावाद् आदिदैविक समष्टि शरीर प्राणमनोविज्ञानेषु ब्रह्मशरीरत्वेन प्रसिद्धेषु ब्रह्मबुद्ध्यवतारक्रमेण आनंदे ब्रह्मबुद्धि प्रतिष्ठिता पिता इति युक्तम्। आनंदस्य ब्रह्मत्वम्, न तु आनंदमयस्य ब्रह्मत्वम्। स्पष्टं भवति न वा? जी स्वामी। तो आनंदमये मयट प्रत्यय श्रवणात् आदिदैविक शरीरादिकार्येषु आध्यात्मिक शरीरादि आदिषु जीव शरीरत्वेन प्रसिद्धेषु जगत्कारणात्म बुद्ध्यवतार क्रमेण आनंदमये तद्बुद्धि प्रतिष्ठापिता। ये अस्य मते श्रीकंठाचार्य मते मयट प्रत्ययः ब्रह्म आनंद ब्रह्मणि आनंद एव प्रतिष्ठापिता, आनंद एव ब्रह्म। किंतु तत्कार्येषु जीवादिषु मयट प्रत्ययेन आनंदमयत्वं तत्र आनंदमयत्वे जीवादीनि प्रतिष्ठापितानि। जीवशरीरत्वेन प्रसिद्धेषु जगत्कारणत्वबुद्ध्यवतारक्रमेण आनंदमये तद्बुद्धि प्रतिष्ठापिता। अतो अयम आनंदमयो जीव एव इति युक्तम्। अन्नमयादीनां भृगुवल्ली उक्त अन्नादिविकारत्ववत् आनंदमयस्यापि तदुक्तानन्दविकारस्य स्थानप्रमाणबलात् प्रतीतेः इति। प्रतीतेः। नैतद्युक्तं यतो नानन्दमये मयड्विकारात् किं न उक्तम्? आनंद विकारस्य स्थान प्रमाणात् बलात् प्रतीतेः। स्थान प्रमाण बलात् या प्रतीतिर्भवति आनंदमये, आनंदमयस्यापि तदुक्त आनंद विकारस्य तत् उक्तं नास्ति, न तद्युक्तम्। यतो नानंदमये मयड विकारार्थः किन्तु प्राचुर्यार्थः अत्र भवति सूत्रार्थः। आनंदमये मयट विकारार्थः न भवति,
किन्तु प्राचुर्यार्थः भवति अग्रे सैषानन्दस्य मीमांसा इत्यादि आरभ्य प्रवृत्तया आनन्दमीमांसया यतो वाचो निवर्तन्त इति श्लोकेन च निर्तिशयत्वरूप रूप तत्प्राचुर्याभिधानात् इयं मयटः प्राचुर्यार्थत्व एव तत्प्राचुर्यं कीदृशम् मयट इत्यस्य अपि बहु अर्थाः सन्ति जी स्वामी। तो कीदृशं प्राचुर्यम् इति आकाङ्क्षोत्थानसम्भवेन तदभिधानरूपस्य आकाङ्क्षित अभिधानत्वेन सङ्गतिलाभात् श्रुत्यन्तरनिरीक्षणसापेक्ष्य स्थानप्रमाणलभ्यार्थ अत्र एक स्थानप्रमाणबलम् आसीत् स्थानप्रमाणलभ्यार्थग्रहणात् विशेष ऐक्यमर्थ अर्थ्य ऐकमर्थक्य आकाङ्क्षापूरकार्थग्रहणस्य उक्ततरत्वात् अत्र मयड् प्रत्ययस्य अन्यत्र श्रुतिषु अत्र मयड् प्रत्यय कस्मिन् प्रयुक्तम् इति यदि विज्ञाय तत्र कस्मिन् अर्थे वर्तते ऐक्यार्थे न विशेष कैमर्थक्य आकांक्षा भवति कैमर्थक्यं किमर्थं कस्मिन् अर्थे मयड् प्रत्ययः प्रयुक्तः इति आकांक्षा भवति तत्पूरकार्थ ग्रहणस्य युक्ततरत्वात् एवं च मयड् प्रत्ययस्य प्राचुर्यार्थत्वात् आनन्दमय शब्दो ब्रह्मणि संगच्छते यदि मयड् प्रत्ययः प्राचुर्ये अर्थे स्वीक्रियते तर्हि आनन्दमय शब्दः ब्रह्मणि संगच्छति नो चेत यदि आनंद शब्दः ब्रह्मणि संगच्छति तर्हि आनन्दमयड् प्रत्ययः तद्विकारः जीवादौ संगच्छति प्रत्युत जीव एव न संगच्छते तो अत्र आनन्दमय शब्देन ब्रह्मणि संगच्छते जीवे न संगच्छते कथम दुख सागर जीव नाम जीवत्वम एव नाम अणुत्वम संसारित्वम सुखित्वम दुखित्वम किं वर्तते अणुः विभुः संसारी सुखी दुखी कर्ता भोक्ता जीवः अस्य आनंद से विकार्यत्वम् अत्र कथं संगच्छति शक्यते वा न शक्यते स्वामी। न शक्यते दुख सागर निमग्नेन तेन आनन्दकणिकायाः अभिदुःसम्पादकत्वात् स्वयं जीवः सुखी दुखी कर्ता भोक्ता संसारी तत्र आनन्दकणिकायाः अपि सम्पादनं जीवेन न शक्यते अतः शरीरादिपञ्चमपर्यायस्थत्वात् शरीरादिपञ्चमपर्यायः शरीरम् अन्नमय आनन्दः पञ्चमपर्यायस्थत्वात् अपि भृगुवल्ली उक्त आनन्दवत् आनन्दमयोऽपि ब्रह्मैव इति अभिप्रायेण शङ्कते कथमस्य आनन्दमयत्वम् अत्र इत्यादि परिहारग्रन्थस्य अयम् अभिप्रायः अग्रे उपरि क्रियताम् अन्नमयो ब्रह्मेति व्यजानात् अन्नमयो ब्रह्मेति न युक्तम् व्यजानात् नहीं अन्नमयो ब्रह्मेति न युक्तम् ब्रह्मपुच्छं प्रतिष्ठा इति ततो भेदेन ब्रह्मणः आनंदमयो ब्रह्मेति न युक्तम् आनन्दमयो ब्रह्म इति न युक्तम् जी। ब्रह्मपुच्छं प्रतिष्ठा इति ततो भेदेन ब्रह्मणः प्रदर्शनात् न च अत्र तत्र ब्रह्मशब्दः आनन्दमय पर एव अन्नमयादिषु तस्य इदमेव शरः अयं दक्षिणपक्षः अयम् उत्तरः पक्षः अयम् आत्मा अयं पुच्छं प्रतिष्ठा अयं प्रतिष्ठा तो तत्र अन्नमयादिषु इत्यादिना तत्तदवच्छिन्नेषु अवयवादिषु शिरः पक्षपुच्छादि कल्पना प्राय पाठेन ब्रह्मानन्दमयोरभेदप्रतीतेरिति तत्र ब्रह्मपुच्छं प्रतिष्ठा ब्रह्म आत्मा आनन्दमात्मा तो एवं एभ्यः वाक्ये तत्र अस्य प्राकरणिकः तत्र कस्मिन् प्रसङ्गे तदुक्तम् इत्येव ऊहनीयम् मनोमये पक्षशिरः पुच्छानाम् ऋक्साम यजुरधर्वाङ्गिरसां तद्भिन्नत्वेन तथा प्रायपाठः सिद्धे
अन्नमयादीनां शिरपक्षादिषु अवयविभावादेः तस्य इदमपि व्यतिरेकनिर्देशावलम्बनस्य सत्त्वात् हि आनन्दमयस्य ब्रह्मत्वे तदेव तस्य पुच्छम् इति व्यतिरेकानिर्देशस्य कथञ्चिदपि आलम्बनासम्भवात् न चात्र ब्रह्मशब्दः प्रणवादिविषयः। तो ब्रह्मशब्दः प्रणवो ब्रह्म इत्यपि उच्यते। प्रणवः सर्ववेदानां सारतत्त्वप्रकाशकः तेन चित्तसमाधानमोक्षूणां विधीयते। तत्र ब्रह्मशब्दः शब्द ब्रह्म इति नामैकदेशग्रहणे नामग्रहण इत्यादि रीत्या इत्यादि न्यायेन भीमसेन भीम एव भवति। एवमेव शब्द ब्रह्म ब्रह्म एव भवति। तो ब्रह्म शब्द प्रणवादि विषयः अस्मिन् प्रसंगे नास्ति। असन्नेव स भवति असद् ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्तमेनं ततो विदुरि इति अनन्तर श्लोके। अत्र श्लोका मन्त्रे वा अस्य अर्थः किं भवति? यत्र प्रेक्षिकया तर्कवितर्केण पूर्वपक्ष उत्तरपक्ष सिद्धांती इत्यादि रीत्या यदस्माभिः शास्त्रार्थः निश्चीयते तस्य को अर्थः? किमर्थं तत् है जी? जी यः असद ब्रह्म जानाति स असत् एव भवति। असन्नेव स भवति। असन्नेव स भवति। किं पापं न कृतं तेन चौरेणात्मापहारेण अन्यथा सन्तमात्मानम् अन्यथा यः प्रतिपद्यते। किं पापं न कृतं तेन चौरेण आत्मापहारेण। ये समस्याति ये वर्तते श्लोकः। जी तो यः असद् ब्रह्म जानाति ब्रह्माणम् अन्यथा जानाति स असत् एव भवति। जी अस्ति ब्रह्मेति चेत् अस्ति असन् इत्यस्य असद्रूपं यद्वा असद् नाम न भवति। ब्रह्मणः अभावापादकम् अभावापादकम् अभानापादकम् द्विप्रकाराणि आवरणानि सन्ति। अभावापादके ब्रह्म नास्ति इत्येव प्रतीयते। यः ब्रह्म नास्ति इति यदि जानाति इति प्रतिपादयति वा स असद्भूतः असदेव भवति। यः सद्भूतं ब्रह्माणं जानाति स सत्कल्पः सद्भवति। यदा सत्पुरुषः सन्नायकः सत् नाम सत्कृतः जी स असद्भवति। अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुः। यः ब्रह्मास्तित्वे यस्य शङ्का नास्ति यः अस्ति ब्रह्माणम् अस्ति भाति प्रियम् एवं विधं ब्रह्माणं जानाति सदादिविशिष्टं ब्रह्माणं जानाति सन्तमेनं ततो विदुः। अत एव जनाः एनं सद्भूतं सद्रूपं जानन्ति। अत्र असत् इत्यस्य अन्यथापि अर्थः ऊह्यते और अवस्तुभूतम् अत्र अन्यथा जानाति यद्वा न भवति इति जानाति। तन्तमेनं ततो विदुः इति अनन्तरश्लोके पठ्यतां जी पंडिते। जी इति अनन्तरश्लोके ब्रह्मणि सदसत्त्वज्ञानयोः इष्टानिष्टफलदर्शनेन तस्य परब्रह्मत्वावसायात्। लोकप्रसिद्धे प्रणवादिषु शङ्का अनवकाशात्। न च अयं श्लोक आनन्दमयविषयः अन्नमयादिपर्यायश्लोकानां पुच्छवद्विषयत्व। अच्छा अत्र लोकप्रसिद्धेषु प्रणवादिषु इति लोकेऽपि प्रणवो ब्रह्मा तत्र ब्रह्मणः ब्रह्मणः वाचकत्वात् प्रणवः और वाच्यः ब्रह्मः अविधेययोः अभेदविपेक्षया ब्रह्म एव प्रणवः प्रणव एव ब्रह्म इत्यपि उपासना पद्धति क्वचित् उपलब्धं। किन्तु अस्मिन् प्रकरणे अस्मिन् आनन्दमयोऽभ्यासात् इत्यस्य सूत्रे आनन्दे मयट प्राचुर्य इत्यादि मयडर्थ
प्रतिपादने ब्रह्मणः शब्दब्रह्म अर्थात प्रणव इति अर्थः न सुसङ्गतम् इति तावता प्रतिपादितम्। अस्य विस्तरः श्वः ध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्ध्येतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानंद घनस्वात्म परमार्थावभास। चलिए नारायण। नारायण भगवान।